वस्त्रस्तोद्या स्थिरवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गुण विशेषविशिष्टायां शुभदो अस्मिन् सरस्वती गोशालस्थित समस्तमालधारण भक्तानां नानानामेभ्यः नानागोत्रेभ्यः दीक्षा विपूर्णास्त्यर्थं श्री महालक्ष्मी ऐश्वर्य प्रसाद्यर्थं शरीर आरोग्यदास्त्यर्थं చెప్పండి अस्माकं सह कुटुंबानां क्षेम धैर्य विजय अभय आयुः आरोग्य अष्ट ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम शरीर आरोग्यता सिद्ध्यर्थं महालक्ष्मी ऐश्वर्य प्रसाद सिद्ध्यर्थं गोपूजां करिष्ये नमः पदंग निर्विघ्नेन समाप्त्यर्थं महागणपति स्मरण च करिष्ये ध्यानं गणानां तवा गणपतिं हवामहे अक्षत्रवेण कविंग वेनामस्त्रस्तं ज्येष्ठराजं ब्रह्मणस्पदानहं गणपतिं सांगं सायुधं सवाहनं गणपतिमावाहयामि स्थापयामि पूजयामि स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु गणपतये नमः ध्यायामि ध्यानं समर्पयामि गणपतये नमः प्रार्थनापूर्वक नमस्कारां समर्पयामि तदनन्तरं श्री गोपूजां करिष्ये ध्यानम् ओं गवामङ्गे सृष्टन्ते भुवनानि चतुर्दश यस्मात् तस्माश्वमेष्य अतः शान्तिं प्रयच्छमे ध्यानं समर्पयामि हिरण्यवर्णां हरिणीं सुरां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावह आवाहनं समर्पयामि ताम् अवह जातवेदो लक्ष्मीर्वगामनीं यस्यां हिरण्यं विन्दे यङ्गाभूषणं रत्नसिंहासनं समर्पयामि एतावानस्व हिम अतोज्जायागुश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपास्नां देवे पादारविन्दय पाद्यं समर्पयामि त्रिपादोर्ध्वदैत्पुरुषः पादोस्यः भवात्मनः तदोग्रामतो शासनानशनेभिः हस्तेषु अर्घ्यं समर्पयामि तस्मात् विराटजायत विराजतः रात्रित्रस्य पस्तामदवरः मुखे आजमणीयं समर्पयामि पुरुषेण हविषा देवा यज्ञमतन्त वसन्तस्य सीदाज्यं ग्रीष्म यज्ञसन्देः वस्त्रैकं समर्पयामि यज्ञपवित्रं परमं पवित्रं प्रजापते सरस्वती आयुष्यमग्रं सुमुखाय नमः ओं ఏకదంతాయ నమః ఓం కేశవాయ నమః ప్రమాదానికి గురైన వాటిని రక్షించడం జరుగుతుంది మాధవాయ నమః ఓం గోవులను దర్శించండి గోవుల వల్ల వచ్చే లాభాలను పొందాలని మనస్ఫూర్తిగా కోరుతున్నాం జై శ్రీరామ్ జై గోమాత ఓం వామనాయ నమః ఓం శ్రీధరాయ నమః ఓం ఋషికేశాయ నమః ఓం పద్మనాభాయ నమః ఓం దామోదరాయ నమః ఓం సంకర్షణాయ నమః ఓం వాసుదేవాయ నమః ఓం ప్రద్యుమ్నాయ నమః ఓం అనిరుద్ధాయ నమః ఓం పురుషోత్తమాయ నమః ఓం అదోక్షజాయ నమః ఓం నారసింహాయ నమః ओम अच्युताय नमः ओम जनार्दन